तुलसीनां किसानं लक्ष्मीशास्त्राणिनामे श्रीरमणं कलामणिं चतुर्वेद्य देवेश्वरा सर्वे विराजते असौ वचनं मधुरं चरितं मधुरं वचनं मधुरं चरितं मधुरं रमितं मधुरं वेदं मधुरं वेदं मधुरं लोकं मधुरं सुखं मधुरं तिलकं मधुरं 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 कारणं मधुरं करणं मधुरं मरणं मधुरं रमणं स्वामिदं मधुरं स्वामिदं मधुरं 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 अखिलं गोञ्जा मधुरा माला मधुरा यमुना मधुरा सलिलं मधुरं कमलं मधुरं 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 अखिलं गोपी मधुरा लीला मधुरा लोकं मधुरं लोकं इष्टं मधुरं तीर्थं मधुरं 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 गोदा मधुरा गावो मधुरायन्ति मधुरा सुरति ललितं मधुरं फलितं मधुरं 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 वल्लभं मधुरं वल्लभं मधुरं स्कन्धे तु प्रथमे प्रोक्ता त्रिविधाधिकारिणः तेषां कर्तव्यनिर्धारो द्वितीये विनिरूप्यते तस्मिन् निर्धारिते वज्राद्याविषयसङ्गता अग्रे च तां प्रवक्ष्यामः तृतीयादिविरुद्धं निर्धारणे अङ्गदितयां वस्तु निर्धारणं पुरा श्रद्धा चेवाविमर्शञ्च वस्तु निर्धारणं पुरा समानेन प्रमेयेन साधने च फलेन च एकत्र मानमे परं साधनमेतत् अतो अत्र वस्तु निर्धारे अध्याय द्वितीयं मदं श्रद्धापि द्विविधालोके श्रोतु वस्तु विवेद फलोपकार्यमङ्गमेतन्नधिकारिं ततो विमर्शापि द्विधा पूर्वम् उत्पत्त्या चोपपत्ति त्रिविधे द्वैततदध्याय ततोदश ततो प्रथमे अध्याये कर्तव्यं विनिरूप्यते वास्तुना दर्शननिर्धारो मानमेय विधेयते पूर्वस्कन्धे अधिकार निर्वणेन परीक्षितो मुख्य अधिकारिं निरूप्य तेन किं कर्तव्यमिति अपेक्षायां भगवत्कृपया सत्संगे सति सर्वतत्त्वं जिज्ञासार्थं प्रश्नकर्तव्यम् प्रथमं प्रश्नद्वयं कृतं सर्वात्मना किं कर्तव्यं ब्रह्मणा च किं कर्तव्यमिति सर्वात्मना कर्तव्यं नाम यस्मिन् कृते कोऽपि पुरुषार्थो न सिद्ध्यति तत् सर्वात्मना कर्तव्यं तथा अधिकारिणो निर्धारिता ततो उत्तरदान समय निर्धारणीयम् ब्रह्मणानां कर्तव्यं निर्धारो द्वितीयम् ये पुनः श्रोतादि पंचपदार्था पुष्टा ते यथा यथामेतत् निरूपणेन
देव निरूपिता भविष्यन्ति काचिद् अग्रे निरूपयिष्यामः अतो द्वयं निरूपण्यं सर्वात्मना कर्तव्यं भीमानस्य कर्तव्यमिति तदार्थं सर्वेषां वस्तूनां यथात्मं निरूप्य परमोखाङ्गं श्रद्धा निरूप्य विचारं च निरूप्य एतेषाम् आवश्यकत्वं तत्तत्पत्रेण निरूपयिष्यामः तत्सर्वात्मना कर्तव्यं निर्धारं चतुर्दशश्लोकीराः वर्याणाम् इत्यादि कर्तव्य निरूपणात् पूर्वमभिनन्दनं वक्तव्यं प्रश्नस्य हेतुत्वार्थं तथा क्षुदितस्य निदानं तथा साकाङ्क्षस्य कर्तव्य कथनम् अधिकार निर्धारस्य कर्तव्य विशेषतः पूर्वप्रश्न शेषतया निरूपणात् अपेक्षापूर्वकारिणं प्रवर्तयन् फलं निरूप्य विधि प्रवर्तयितुं न शक्नोति अतः फलनिर्धारार्थम् अधिकारो निरूपणीय तथा दोषत्रयं निराकार्यं तदा तत्रयश्लोका तथा वर्यान् प्रश्नाभिनन्दति वर्यान् ये सते प्रश्न कुतो लोकाहितोऽयत आत्मविसम्मत पुंसां श्रोतव्यादिषु प्रश्नेषु मध्ये प्रथमतः पृष्टः सर्वात्मना किं कर्तव्यमिति एष प्रश्नवर्यान् श्रेष्ठः उत्तमत्वेतुमान् अतः स तथोपकाराय अन्ये च अन्यतम् अस्मिन्नस्ति महतां सम्बन्धिनः आत्मैतः सम्बन्धे आत्माविदम् अयं प्रश्नः सम्मतम् अनेन अत्र प्रश्न उत्तरे बुद्धेर्भेदो देह इति सूचितम् किञ्च पुंसां सर्वेषां विचारकाणां स्वतन्त्राणाम् अयं प्रश्न सम्मत इति सम्बन्धः तस्मात् ततो उत्तरं कथयिष्यामीति भावः इदानीं फलप्रेप्सु अधिकारिणां निर्धारितुं सर्वेषाम् एकं कर्तव्यं नास्ति इत्याह श्रोतव्यादिनी राजेन्द्र नूनां सति सहस्रश अपश्यताम् आत्मतत्त्वं ग्रहेषु ग्रमेदिनम् अग्रिम प्रश्नानाम् अभिनन्दनात् गौणता सूचितेव तथापि यदि राज्ञः तथा आकांक्षा दृढभवेत् तदा प्रथमे उच्यमानं न सम्यक् अवगम्येत अधिकारी निरूपणावस्थावे श्रोता विद्यानापि निराकरोति राजेन्द्र इति सम्बोधनं बहुविधा पुरुषा अवयवद्रष्टा बहूनि च शास्त्राणि ततदा तेषां वा न कोऽपि पुरुषार्थ सिद्धेति तदनुभवस्य सम्बन्धि प्रदर्शिताः प्रश्नेनोभिरिति वचनाच्च ज्ञापनायो उत्तरेत्याह तर्हि तानि कुतो न वक्तव्यानि तदा तत्राह सन्ति सहस्रश इति मत्कथनात् पूर्वमेव मत्कथनम् अपेक्षया सहस्रशः सन्ति सामान्येषु स्वविपेतनां प्रवेशार्थम् अपश्यताम् आत्मतत्त्वमिति आत्मना तत्त्वं मनारोपितं रूपं तत्शास्त्रभावत् पश्यतां लोके व्यवहारेण आत्मारोपितयो दृश्यते ध्यानिरूप संबलितवान् कथम् उपाय विद्यमाने ते आत्मतत्त्वं न जानन्ति तत्र घ्रे ग्रामेदिनामिति एते विविक्त आत्मरूपं ज्ञात्वा किं कर्तव्यं ते ग्रामेदिन ग्रहयो परिवर्तिताम् अतः तेषां ग्रहोपयोगी यद्भवेत् तदेव ज्ञातव्यम् विविक्तात्मा तु ग्रहस्य बालकः अतो न ज्ञातव्यम् ग्रहेषु इति निमित्तसप्तमी तेषां गृहे बुद्धिरस्ति ग्रहे कनिष्ठा भविष्यामीति अतो ग्रहा प्राप्तव्या तस्मात् एव भूः बुद्ध्वा ग्रहस्येति तामे बुद्धिं सम्पादयन्ति सा च लोकसिद्धग्रन्थिरेव पुष्टान् अस्मद्वाक्यमपेक्षते अतः तद्वे विषयकत्वम् अहं प्रश्नो न साधु अनेन म्रियमाणविषयको अयं प्रश्नः स्तुतो न वा निन्दित इति तदुत्तरमग्रे वक्ष्यते इति सम्भाष्यते ननु केवलं ग्रहार्थे कथं तेषां बुद्धिः सद्बुद्धिसाधनानां विद्यमानत्वात् तथा निन्द्रिया ह्रियते नक्तं
व्यवायेन च वायवो दिवाचार्त्याया राजन् कुटुम्बवर्णेन वा निद्राहिते नक्तमिति सत्सङ्गसाधनीभूतं समयोते सं नास्ति तत्समयस्य न्यायेव अपहरात् तदा निद्रा चेता च अर्धसायुरुत्तवत्यो तथा निद्रा नक्तं वयोर्यते रात्रि समन्ध्यायोः अज्ञानेन गच्छति दिवाच देवाय दिन समन्ध्यायोः अर्चया गच्छति अज्ञानादन्यथा ज्ञानाच्च सर्वमायुर्गच्छति देवोक्तं ज्ञानो सर्वरात्रि निद्रा गच्छति तथा व्यवायेन च वयति चकारार्थत साधनेन नवेनेति प्रकारद्वयं परित्यज्य नान्यपक्षतेषु सम्भाव्यते वयशब्देन पुरुषार्थ साधनीभूतमायोः तारुण्यम् एव ततः चेद्गतं जरठः किन्नु साधयेत् बालोवन् अर्थेयान्ध्रस्य मूलं धनं चकरं निन्द्रियम् अर्थार्थं प्रयत्नेन सिद्ध्यार्थे कुटुम्बवर्णेन वा ननु वैराग्यसाधनानां जायमानत्वात् कथं ते संग्रहे चिकित्सा न जायते तथा देहात्य कलत्रादि आत्मसैने च स्वस्वपि तेषां प्रमत्तो निधनं पश्यन् अपि न पश्यति त्रयोग्रहे मुख्याः ते पुत्रवाय च तन्मुनकानि ते च स्वभावतो गुणातश्च दुष्टा अत आत्मनाशकान् ये अस्य परिकरा भवन्ति ते पोषयन्ति एते आत्मसंज्ञापि आत्मनमेव शत्रुवे घातयन्ति अथवा सतं ननु किमर्थो यद्देवं ते आत्मघातदोषेण पोषिता निधनं प्राप्नुवन्ति तदा दुष्टानां नाशे आत्मनिष्ठो भवेत् तदन्तस्थदोषान् न जायत इत्याप्रमत्त इति यथा अत्यन्तं मदिरामत् गतमपि वस्त्रं स्वसन्नेऽपि देहं वस्त्रागमनं नानुसन्दते तदा यमपि मृतानामपि तान् पश्यान् जीवत ये इव तदर्थं प्रयतते तस्मात् भाव्यान्तर्दोषः व्याप्तत्वात् आयुर्सुवृत्ताक्षयात् ग्राह्येव परिवशीत बुद्धित्वात् तेषां सूत्रव्याधि न प्रष्टव्य इत्यर्थः बुद्धिशायोः च दोषाणाम् अभावं करणं यत् तस्य नैत्येव भविष्यन्ति तस्य न अधिकारिणः अकारिताम् एवं प्रश्नमभिनन्दनं च साधनं परिवर्त्य अभयम् इच्छतामुपायमाह तस्मात् भारत सर्वात्मना भगवान् हरीश्वर श्रोतव्य कीर्तितव्य च स्मर्तव्य चेत् श्रोष्यतावयम् अस्मादाद्य एव प्रश्नसमीचीन तस्मादन्यविषयश्च समीचीन तस्मात् येषां संसारावयमस्ति तद्भयं निवृत्त्यर्थं च यतन्ते तेषाम् अभयमिच्छतां भगवान् श्रोतव्य यदपि अत्र युक्तिर्वक्तव्या तथापि बहिर्मुखस्य बुद्धिर्युक्ते अपि न गृह्णाति स्वभावतो अधिकारी वक्तव्य सदा भारतेति विशिष्टाधिकारदौतिकम् उक्तविश्वासाय दौष्कृतिरत्याङ्गा अङ्गमायामिति भरतस्य मायामोहाभावात् तद्धर्मपुरस्सरं तद्वंशोत्पन्नानामपि मायामोहभावात् उक्तविश्वासः ननु